गोविन्द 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 गोविन्द। हरिः ॐ सहस्रशीर्षा पुरुषः सहस्राक्षः सहस्रपात् स भूमिं विश्वतो वृत्वा यदिष्ठद्दशाङ्गुलम् पुरुष एवेदं सर्वम् यद्भूतं यच्च भव्यम् उतामृतत्वस्येषा नः यदन्येनातिरोहति एतावानस्य महिमा ज्यायागुश्च पूरुषः पादोऽस्य विश्वा भूतानि त्रिपादस्यामृतं दिवि त्रिपादोर्ध्वमुदे पुरुषः पादोऽस्येह भवात् पुनः ततो विश्वं व्यक्रामत् शासनानशने अभि तस्मात् विराडजायत विराजो अधिपूरुषः स जातो अत्यरिच्यत पश्चात् भूमिमथो पुरः पुरुषेण हविषा देवा यज्ञमतन्वता सन्तो अस्यासीदाज्यम् ग्रीष्म इद्मः शरद्धविः सप्तास्यासन् परिधयः त्रिसप्त समिधः कृताः देवायज्ञं तन्वानाः बद्धन् पुरुषं पशुम् तैयज्ञं बर्हिषि प्रोक्षन् पुरुषं जातमग्रतः तेन देवायजन्ता साध्यार्षयश्च ये तस्माद्यज्ञात् सर्वहुतः सम्भृतं पृषदाज्यम् पशुविस्तागश्चक्रे वायव्यान् आरण्यान् ग्राम्याश्च ये तस्माद्यज्ञात् सर्वहुतः च सामानि जज्ञिरे छन्दागुंसि जज्ञिरे तस्मात् यजुस्तस्मादजायत तस्मादश्वा अजायन्त एके चोभयादतः गावो हजज्ञिरे तस्मात् तस्माज्जाता अजावयः पुरुषं व्यदधुः प्रतिधा व्यकल्पयन् मुखं किमस्य कौ बाहु राहुरूपाद उच्येते ब्राह्मणोऽस्य मुखमासीत् बाहुराजन्यकृतः पूरो तदस्य यद्वैश्यः तद्भ्यागुं शूद्रो अजायत चन्द्रमा मनसो जातः चक्षुः सूर्यो अजायत मुखादिन्द्रश्चाग्निश्च प्राणाद्वायुरजायत नाभ्यासीदन्तरिक्षम् शीर्ष्णाद्यो समवर्तत तद्भ्यां भूमिर्दिशश्रोत्रात् तथा लोकाकुम्भकल्पयन् वेदाहमेतं पुरुषं महान्तम्
आदित्यवर्णं तमसस्तु पारे सर्वाणि रूपाणि विचित्य धीरः नामानि कृत्वा विवदनुयदास्ते ध्याता पुरस्ताद्यमुदा जहार शक्रः प्रविद्वान् प्रदिशश्च तस्रः एवं विद्वानमृत इह भवति नान्यः पन्था अयनाय विद्यते यज्ञेन यज्ञमयजन्त देवाः सर्वं प्रतिष्ठितम् तस्य मध्ये महानग्निर्विश्वार्चिर्विश्वतो मुखः सोऽग्रभुग्विभजन् तिष्ठन्नाहारमजरः कविः सन्तापयति स्वं देहमापाददलमस्तकं चकार देवः पृथिवीमेष एता चक्रमेश तच्च सम्महित्वा विष्णुरस्तु तव गुह्यस्य स्थविरस्य नाम ततो देवावन्तु नो यतो विष्णुर्विचक्रमे दिव्या सप्तधामभिः इदं विष्णुर्विचक्रमे त्रेधानि दधे पदम् समूढमस्य पागुंसुरे त्रीणि पदा विचक्रमे विष्णुर्गोपा अवाभ्यः ततो धर्माणि धारयन् विष्णोः कर्माणि पश्यत यतो व्रतानि पस्पशे इन्द्रस्य युज्यः सखा विष्णोः परमं पदगुं सदा पश्यन्ति सूरयः दिवीव चक्षुरा ततम् तद्विप्रासो विभन्यवो जागृवागुं रसमिन्धते विष्णोर्यत्परमं पदम् हिरण्यवर्णां हरिणीं सुवर्णरजतस्रजाम् चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो महावः आवह जातवेदो लक्ष्मीमनपगामिनी यस्यां हिरण्यं विन्देयङ्गामश्वं पुरुषानहम् अश्वपूर्वामध्यां हस्तिनाथप्रबोधिनी श्रियं देवीमुपह्वये श्रीर्मा देवीर्जुषतां सोऽस्मितां हिरण्यप्राकारामार्द्राञ्ज्वलन्तीं तृप्तां तर्पयन्ति पद्मे स्थितां पद्मवर्णां तामिहोपह्वये श्रियं चन्द्रां प्रभासा यशसा ज्वलन्तीं श्रियल्लोके देवजुष्टामुदारां पद्मिनीमीं शरणमहं प्रपद्ये लक्ष्मीर्मे नश्यतां त्वां वृणे आदित्यवर्णे तपसोऽधिजातो वनस्पतिस्तव वृक्षोतबिल्वः स्य फलानि तपसानुदन्तु मायान्तरायाश्च बाह्या अलक्ष्मीः उपैतु मां देवसखः कीर्तिश्च मणिना सह प्रादुर्भूतोऽस्मि राष्ट्रेऽस्मिन् कीर्तिवृद्धिं ददातु मे क्षुत्पिपासामलाञ्ज्येष्ठा लक्ष्मीर्नाशयाम्यहम् अभूतिमसमृद्धिं च सर्वान् निर्णुत मे गृहात् गन्धद्वारान्
धर्षां नित्यपुष्टाङ्गरीषिणी ईश्वरीगुं सर्वभूतानां तामिहोपह्वये श्रियम् मनसः काममातोतिं वाचः सत्यमशीमहे पशूनां रूपमन्नस्य मयि श्रीश्रयतां यशः कर्दमेन प्रजा भूता मयि सम्भव कर्दमा श्रियं वासय मे कुले मातरं पद्ममालिनी आपसृजन्तु स्निग्धानि चिक्लीतव समे गृहे निज देवीं मातरं श्रियं वासय मे कुले आर्द्रायः करिणीं यष्टिं पिङ्गलां ब्रह्मवर्चसः पितॄणां श्रोत्रं चक्षुर्मनः देवी हिरण्यगर्भिणी देवी प्रसोदरी सदने सत्यायने सीता समुद्रवती सावित्री हनो देवी मह्ययी महोधरणे महोव्यधिष्ठा शृङ्गे शृङ्गे यज्ञे यज्ञे विभीषणे इंद्रपत्नी व्यापिनी सुरसरिहा वायुमती जलशयनी श्रियं धाराजा सत्यन्धो परिमेदिनी स्वपरिधत्तङ्गाया विष्णुपत्नी महीं देवीं माधवीं माधवप्रिया लक्ष्मीं प्रियसखीं देवीं नमाम्यच्युतवल्लभा धनुर्धरायै विद्महे सर्वसिद्ध्यै च धीमहि तन्नो धरा प्रचोदयात् धनुर्धरायै विद्महे सर्वसिद्ध्यै च धीमहि तन्नो धरा प्रचोदयात् शृण्वन्ति श्रोणाममृतस्य गोपा पुण्यामस्य उपशृणोमि वाचम् महीं देवीं विष्णुपत्नीमजूर्या प्रतीचीमेनागुं हविषा यजामः त्रिधा विष्णुरुगायो विचक्रमे महीं दिवं पृथिवीमन्तरिक्षम् अच्छोनैति श्रव इच्छमाना पुण्यश्लोकं यजमानाय कृण्वती कृतवती सवितराधिपत्यै पयस्वतीरन्तिराशानो अस्तु ध्रुवादिशां विष्णुपत्न्यघोरास्येषाना सहसोयामनोता बृहस्पतिर्मातरिष्वोतमायुः सन्धुवाना वाता अभिनो गृणन्तु दृष्टम्भो दिवो धरुणः पृथिव्या अस्येषाना जगतो विष्णुपत्नी शन्नो मित्रः शं वरुणः शन्नो भवत्पर्यमा शन्न इन्द्रो बृहस्पतिः शन्नो विष्णुरुक्रमः नमो ब्रह्मणे नमस्ते वायो त्वमेव प्रत्यक्षं ब्रह्मासि त्वामेव प्रत्यक्षं ब्रह्म वदिष्यामि ऋतं वदिष्यामि सत्यं वदिष्यामि तन्मामवतु तद्वक्तारमवतु भवतु वक्तारम् ॐ शान्ति शान्ति शान्तिः शन्नो मित्रः
पश्यं वरुणः शन्नो भवत्वर्यमा शन्न इन्द्रो बृहस्पतिः शन्नो विष्णुरुक्रमः नमो ब्रह्मणे नमस्ते वायो त्वमेव प्रत्यक्षं ब्रह्मासि त्वमेव प्रत्यक्षं ब्रह्मावादिशम् कृतवादिशं सत्यमवादिशम् तन्मावीत तद्वक्तारमावीत आवीद्वक्तारम् ॐ शान्ति शान्ति शान्तिः सहनावतु सहनौ भुनक्तु वीर्यङ्करवावहै तेजस्विनावधीतमस्तु मा विद्विषावहै ॐ शान्ति शान्ति शान्तिः नमो वाचे याचोदिताय चानुदिता तस्यै वाचे नमो नमो वाचे नमो वाचस्पतये नमर्षिभ्यो मन्त्रकृभ्यो मन्त्रपतिभ्यो मामावृषयो मन्त्रकृतो मन्त्रपतयः पराधुर्माहवृषीन् मन्त्रकृतो मन्त्रपतिं परादां वैश्वदेवीं वाचमुद्यासवं शिवामदस्ताञ्जुष्टान् देवेभ्यः शर्म वेद्यो शर्म पृथिवी शर्म विश्वमिदं जगत् शर्म चन्द्रश्च सूर्यश्च शर्म ब्रह्म प्रजापति भूतं वदिष्ये भुवनं वदिष्ये तेजो वदिष्ये यशो वदिष्ये तपो वदिष्ये ब्रह्म वदिष्ये सत्यं वदिष्ये तस्मात् अहमिदमुपस्तरणमुपस्तृण उपस्तरणं मे प्रजाये पशूनां भूयादुपस्तरणमहं प्रजाये पशूनां भूयासं प्राणापानो मृत्योर्मापातं प्राणापानो मामाहादिष्टं मधुमनिष्ये मधुजनिष्ये मधुवक्ष्यामि मधुवदिष्यामि मधुमतीं देवेभ्यो वाचमुद्यासगं शुश्रूषेण्यां मनुष्येभ्यस्तं मा देवा अवन्तु शोभायै पितरो नुमदन्तु शान्ति शान्ति शान्तिः गच्छय्योरावृणीमहे यज्ञाय यज्ञपतये दैवी स्वस्तिरस्तु नः स्वस्तिर्मानुषेभ्यः ऊर्ध्वञ्जिगातु भेषजम् शन्नो अस्तु द्विपदे चतुष्पदे ॐ शान्ति शान्ति शान्तिः नवतः पवतां मातरिश्वासन्नस्तपतु सूर्यः निशं भवन्तु नः शगुं रात्रिः प्रतिधीयता शमुषा नो व्युच्छतु शमादित्य उदेतु नः नश्यन्तमा भव सुमृळीका सरस्वती देव्योमसन्दृशी ैवास्त्वशिवास्तु मध्वास्तु मन्तो भूयास्ममाभास्तोश्चित्स्मह्यवास्तु स भूयात्
योऽस्मान् वेष्टियम् च वयम् विष्मः प्रतिष्ठासि प्रतिष्ठावन्तो भूयास्ममा प्रतिष्ठायाश्चिस्मह्यप्रतिष्ठः स भूयात् योऽस्मान् द्वेष्टियम् च वयम् द्विष्मः वाहि भेषजम् विवातवाहि यद्रपः रघुं हि विश्वभेषजो देवानां दूत ईयसे वाविमौ वातो वात आसिन्धोरापरावतः रक्षम्ये अन्य आवातु पराण्यो वातु यद्रपः यदहो वातते गृहे मृतस्य निधिर्हितः ततो नो देहि जीवसे ततो नो देहि भेषजम् ततो नो मह आवह वात आवातु भेषजम् शम्भोर्मयो भूर्नो हृदे प्रणआयुगुंसितारिषत् इन्द्रस्य गृहसितं त्वा प्रपद्ये सघुस्साश्वः सहायन्मे अस्ति तेन प्रपद्ये भुवः प्रपद्ये शुभः प्रपद्ये भोर्भुवः शुभः प्रपद्ये वायुं प्रपद्ये नातान् देवतां प्रपद्ये श्वानमाखणं प्रपद्ये प्रजापतेर्ब्रह्मकोशं ब्रह्म प्रपद्य ॐ प्रपद्ये अन्तरिक्षम् उर्वन्तरं बृहदग्नयः पर्वताश्च ययावात स्वस्त्या स्वस्ति मां त्वया स्वस्त्या स्वस्ति मानसानि प्राणापानौ नृत्योर्मापातं प्राणापानौ मामाहाजिष्टं मयि मेघां मयि प्रजां मयि यज्ञस्तेजो दधातु मयि मेधां मयि प्रजां मयीन्द्र इन्द्रियं दधातु मयि मेधां मयि प्रजां मयि सूर्यो भ्राजो दधातु युभिरक्तुभिः परिपातमस्मानरिष्टेभिरश्विना सौभगेभिः तन्नो मित्रो वरुणो मामहन्तामदितिः सिन्धः पृथिवी उदद्यौः यानश्चित्र आभुवदूती सदा वृधः सखा तया सजिष्टया वृता स्वा सत्यो मदानां मगुंहिष्ठो मत्सदन्धसः गृहाचिदारुजेवसो अभीषुरः सखीनामभिता चरितॄणा शतं भवास्योतिभिः सुपर्णा उपसेदुरिन्द्रं प्रियमेधारुषयो नाधमानाः पध्वान्तमोर्नुहि पूर्धिचक्षुर्मध्यस्मान्निधयेव बद्धान् शन्नो देवीरभीष्टयापो भवन्तु पीतये शय्योरभिस्रवन्तु नः ईशानावार्याणां क्षयन्तीश्चर्षणीनाम् अपोयाचामि भेषजम् सुमित्रानाप ओषधयः सन्तु दुर्मित्रास्तस्मै भूयासुर्योऽस्मान् द्वेष्टियम् च वयम् द्विष्मः पोहिष्ठामयो भुवस्तान ऊर्जे दधातन महेरण
रक्षसे यो वः शिवतमो रसस्तस्य भाजयते हनः उषतीरिव मातरः तस्मा अरङ्गमामवो यस्य क्षयाय जिन्वथा आपो जनयथा च नः पृथिवी शान्ता चाग्निना शान्ता सा मे शान्ता शुचगुं शमयतो अन्तरिक्षगुं शान्तं तद्वायुना शान्तं तन्मे शान्तगुं शुचगुं शमयतु यो शान्ता सा नित्येन शान्ता सा मे शान्ता शुचगुं शमयतो पृथिवी शान्तिरन्तरिक्षगुं शान्तिर्द्यौ शान्तिर्दिशः शान्तिरवान्तरदिशाः शान्तिरग्निः शान्तिर्वायुः शान्तिरादित्यः शान्तिश्चन्द्रमाः शान्तिर्नक्षत्राणि शान्तिरापः शान्तिरोषधयः शान्तिर्वनस्पतयः शान्तिर्गौः शान्तिरजा शान्तिरश्वः शान्तिर्पुरुषः शान्तिर्ब्रह्म शान्तिर्ब्राह्मणः शान्तिः शान्तिरेव शान्तिः शान्तिर्मे अस्तु शान्तिः तयाहगुं शान्त्या सर्वशान्त्या मह्यं विपदे चतुष्पदे च शान्तिं करोमि शान्तिर्मे अस्तु शान्तिः श्रीश्च ह्रीश्च धृतिश्च तपो मेधा प्रतिष्ठा श्रद्धा सत्यं धर्मश्चैतानि मोत्तिष्ठन्तमनोत्तिष्ठन्तु मामागुः श्रीश्च ह्रीश्च धृतिश्च तपो मेधा प्रतिष्ठा श्रद्धा सत्यं धर्मश्चैतानि मामाशिषुः उदायुषा स्वायुषो दोषधेनागं रसेनोत्पर्जन्यस्य शुष्मेनोदस्ताममृतागुम् अनो तच्चक्षुर्देवहितं पुरस्ताच्छुक्रमुच्चरत् पश्येम शरदः शतं जीवेम शरदः शतं नन्दाम शरदः शतं मोदाम शरदः शतं भवाम शरदः शतगुं शृणवाम शरदः शतं रप्रवाम शरदः शतमजीतास्याम शरदः शतं योक्षसूर्यं दृशे महतोर्णवात् विभ्राजमानः शरीरस्य मध्यात् समावृषभो लोहिताक्षः सूर्यो विपश्चिन्मनसा पुनातु ब्रह्मणश्चोतन्यसि ब्रह्मण आनेस्थो ब्रह्मण आवपनमसि धारितेयं पृथिवी ब्रह्मणा महे धारितमेने महदन्तरिक्षं दिवन्दाधार पृथिवीगं सदेवान्यहं वेद तदहं धारयामि मामद्वेदोऽधिविस्रसते मनीषे मा विशतागुं समीचीभूतस्य भव्यस्यावरुध्यै सर्वमायुरयामि सर्वमायुरयाणि आभिर्येर्भिर्यतो नभो नमाप्यायय हरिवो वर्धमानः स्तोतृभ्यो महिगोत्रारुदासि भूयिष्ठभाजो अधते स्यामा ब्रह्म प्रवदिष्म तन्नो मासीत्।
शान्तिः शान्तिः शिक्षाम्याख्यास्यामः बलं सामसन्तानः इत्युक्तशिक्षाध्यायः अहनो यशः अहनो ब्रह्मवर्चसम् अथातः सगुंहिताय उपनिषदं व्याख्यास्यामः स्वधिकरणेषु अधियोगमधिज्योतिषमधिविद्यमधिप्रजमध्यात्मम् तामहासंहिता इत्याचक्षते अधिघोरम् पृथिवीपूर्वरूपम् योरुत्तररूपम् आकाशः सन्धिः सन्धानम् इत्यधिलोकम् अधाधिज्योतिषम् अग्निपूर्वरूपम् आदित्य उत्तररूपम् आपस्सन्धिः विद्युदस्सन्धानम् इत्यधिज्योतिषम् अथादिविद्यम् आचार्यः अन्ते वास्योत्तररूपम् विद्यासन्धिः प्रवचनगम् सन्धानम् इत्यधिविद्यम् अथाभिप्रजम् मातापूर्वरूपम् पितोत्तररूपम् प्रजासन्धिः प्रजननगम् सन्धानम् इत्यधिप्रजम् अधाध्यात्मम् अधराहनः पूर्वरूपम् उत्तराहनुरुत्तररूपम् वाक्सन्धिः वासन्धानम् इत्यध्यात्मम् इति मामहासगुंहिता प्रजया पशुभिः ब्रह्मवर्चसेनान्नाद्येन सुवर्गेण लोकेण यच्छन्दसा वृषभो विश्वरूपः छन्दोऽभ्याच्यमृता सम्बभूव समेन्द्रो मेधया देवधारणो भूयासं शरीरं मे विचर्षणं जिह्वा मे मधुमत्तमा कर्णाभ्यां भूरि विश्रुवं ब्रह्मणः कोशासि मेधया पिहितः श्रुतं मे गोपाय वहन्ति चीरमात्मनः अस्मिन् सहस्रशाखे भगाहन्वयि मृजे स्वाहा प्रवगायन्ति यथा मासा अहर्जरम् एवं मां ब्रह्मचारिणः तरायन्तु सर्वतः स्वाहा दिवेशोऽसि प्रमाभाहि प्रमापद्य स्वार्भुवस्व भरिति वा एतास्ति स्वव्याहृदयः सामुहस्मै मां चतुर्थी महाचमस्य प्रवेदयते इति तद्ब्रह्मा आत्मा
अन्तरिक्षम् सुवरित्यसौ लोकः इत्यादित्यः इति चन्द्रमाः चन्द्रमसा वाव सर्वा नित्योदेगं शिमयन्ते भूरिति वारुचः ब्रह्मा सर्वेऽस्मै देव बलिमावहन्ति हृदय आकाशः तस्मिन्नयं पुरुषो मनोमयः अमृतो हिरण्मयः अन्तरेण तालुके एषस्तन इवावलम्बते इन्द्रयोनिः यत्रासौ केशान्तो विवर्तते ह्यशीर्षकपाले यज्ञो प्रतिष्ठते व इति वायौ सुहरित्यादित्ये इति ब्रह्मणि आप्नोति स्वराज्यम् आप्नोति मनसस्पतिम् वाक्पतिश्चक्षुष्पतिः शुश्रोत्रं मनोवात्वग् चर्ममोघं सग्स्नावास्ति मज्जा एतदधिविधाय ऋषिरवोचत् पाङ्कं वा इदगुं सर्वम् पाङ्क्तेनैव पाङ्क्तज्ञस्पृणोतीति ओमिति ब्रह्मा इति इदगुं सर्वम् ओमित्येतदनुकृतिः स्म वा अप्योश्रावयेत्याश्रावयन्ते ओमिति सामानि गायन्ति ॐ सोमिति शस्त्राणि शगुंसन्ते ओमित्यध्वर्युः प्रतिगरं प्रतिगृणाति ओमिति ब्रह्मा प्रसौते ओमित्यग्निहोत्रमनुजानाति ओमिति ब्राह्मण प्रवक्ष्यन्नः ब्रह्मोपाप्नवानीति ब्रह्मैवोपाप्रवचने च प्रवचनश्च स्वाध्याय प्रवचने च जातिश्च स्वाध्याय प्रवचने च सत्यमिति सत्यवचाराचेतरः इति तपो नित्यः पौरुषिष्टिः स्वाध्याय प्रवचने देवेति नाको मौत्कल्यः अधितपस्तद्धितपः अहं रक्षस्य रेरिव कीर्तिः पृष्ठं गिरेरिव ऊर्ध्वपवित्रभाजिनेव स्वमृतमस्मि रविनगुं सवर्चसं सुमेधामृतोक्षितः विच्छृशङ्कोर्वेदानुवचनम् वेदमनोच्याचार्योऽन्ते भासिन मनुषास्ते सत्यं वद धर्मं चरा स्वाध्यायान्मा प्रमदः आचार्याय प्रियं धनमाहृत्य प्रजातन्तं माव्यवच्छेत्स्ये लोक्षा धर्मकामास्युः ते तेषु वर्तेतम् तथा तत्र वर्तेताभ्याख्यादेषु एकत्र ब्राह्मणाः संवर्षिणः युक्ताः अलोक्षाधर्मकामास्युः तेषु वर्तेरन् तथा तेषु वर्तेताः देशः देश उपदेशः
एवमुपासितव्यम् एवमुचैतदुपास्यम् सहस्रशीर्षा पुरुषः सहस्रपाद सभूमिं विश्वरूपा अत्यदुष्टकराङ्गुणम् पुरुष एवेदगुं सर्वम् यद्भूतं यच्छमयम् उदामृतत्वस्येनानः निरञ्जनाभिरोहति एतावानस्य महिमा रारस्यामृतं दिवे राधोद्भवः कालोऽस्येह
Namo Narayanaaya